ते मी केलेली नाहीये. नाही कोणाची म्हण त्याला काय, क्लासमध्ये शिकलेले आहेत. किंवा पतंजली योगसूत्र म्हण. हा म्हण. अथ योगानुशासनम योगश्चित्तवृत्तिनिरोधः तदा द्रष्टुस्वरूपेवस्थानं वृत्तिसारूप्यम् इतरत्र वृत्तयः पञ्चतयः क्लिष्टाः प्रमाणविपर्यविकल्पनिद्राश्रुतयः प्रत्यक्षानुमानागमः प्रमाणानि विपर्यो मिथ्याज्ञानमतद्रूपप्रतिष्ठं शब्दज्ञानानुपातिवस्तुशून्यो विकल्पः अभाव प्रत्ययालंबना वृत्तिर्निद्रा अनुभूतविषया संप्रमोषः स्मृतिः अभ्यास वैराग्याभ्यान्तर्निरोधः तत्र स्थितो यत्नोऽभ्यासः स तु दीर्घकालनैरन्तर्य सत्कारासेवितो दृढभूमिः दृष्टानुशविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यं तत्परं पुरुषख्यातेर्गुणवैतृष्ट्यं वितर्कविचारानन्दाश्रितानुगमा सम्प्रज्ञातः विरामप्रत्ययाभ्यासपूर्वः संस्कारशेषोऽन्यः भवप्रत्ययो विदेहप्रकृतिलयानां श्रद्धावीर्यश्रुतिसमाधिप्रज्ञापूर्वकैतरेषां तीव्रसंवेगानामासन्नः मृदुमध्यादिमात्रत्वात् ततोऽपि विशेषः ईश्वरप्रणिधानाद्वा क्लेशकर्मविपाकाशयैर्परामृष्टपुरुषविशेषे ईश्वरः तत्र निरतिशयं सर्वज्ञबीजं स पूर्वेषामपि गुरुकालेनानवच्छेदात् तस्य वाचकप्रणवः तज्जपस्तदर्थभावनं ततः प्रत्यक्चेतनाधिगमोऽप्यन्तरायाभावश्च व्याधिश्चानुसंशयप्रमादालस्याविरतिभ्रान्तिदर्शनात् भूमिकत्वानोऽस्ति तत्त्वानि चित्तविक्षेपास्यन्तरायाः दुःखदौर्मस्याङ्गमे जयत्वश्वासप्रश्वासाविक्षेपसो भुवः तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः मैत्रीकरुणामुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातश्चित्तप्रसादनं प्रच्छरधनविधारणाभ्यां वा प्राणस्य विषयवती वा प्रवृत्तिरुत्पन्ना मनसस्थितिनिबन्धने विशोका वा ज्योतिष्मती वीतरागविषयं वा चित्तं स्वप्ननिद्राज्ञानालम्बनं वा यथा विमतध्यानाद् वा परमाणुपरमत्वान्तोऽस्य वशीकारः क्षीणवृत्तेरभिजातस्यैव मणेर्ग्रहीतृग्राह्येषु तत्सततनिर्गणता समापत्तिः स्मृतिपरिशुद्धौ स्वरूपशून्येवार्थमात्रनिर्भासा निर्वितर्का एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता सूक्ष्मविषयत्वं चालिङ्गपर्यवसानं ता एव सबीजसमाधिः निर्विचारवैचारद्येध्यात्मप्रसादः ऋतुम्बरा तत्र प्रज्ञा श्रुतानुमानप्रज्ञाभ्यामन्यविषयाविशेषात्वात् तज्जत्संस्कारो न संस्कारप्रतिबन्धी तस्यापि निरोधे सर्वनिरोधान्निर्बीजसमाधिः इति श्रीपातञ्जले योगशास्त्रे समाधिनिर्देशो नाम प्रथमपादः। अथ साधनपादः तपस्वाध्यायेश्वरप्रणिधानानि क्रियायोगः समाधिभावनार्थक्लेशतनूकरणार्थश्च अविद्यास्मितारागद्वेषाभिनिवेशाः क्लेशाः अविद्याक्षेत्रमुत्तरेषां प्रसुप्ततनुविच्छिन्नोदाहराणाम् अनित्याशुचिदुःखानात्मसु नित्यशुचिसुखात्मख्यातिरविद्या दुग्दर्शनशक्त्योरेकात्मतेवास्मिता सुखानुशयीरागः दुःखानुशयीद्वेषः स्वरसवाही विदुषोऽपि तथा रूढो विनिवेशः ते प्रतिकसवहेयाः सूक्ष्माः ध्यानहेयाः सद्वृत्तयः क्लेशमूलकर्माशयो दृष्टा दृष्टजन्मवेदनीयः सति मूले तद्विपाको जात्यायुर्भोगाः तेलादपरितापफलाः पुण्यापुण्यहेतुत्वात् परिणामतापसंस्कार दुःखैर्गुणवृत्तिविरोधाच्च दुःखमेव सर्वविवेकिनः हेयं दुःखमनागतं द्रष्टुदृश्ययोः संयोगो हेयहेतुः प्रकाशक्रियास्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यं विशेषाविशेषलिङ्गमात्रलिङ्गानि गुणपर्वाणि द्रष्टादृशिमात्रशुद्धो
तत्प्रतिषेधार्थमेकतत्त्वाभ्यासः मैत्री करुणामुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविचाराणां भावनातश्चित्तप्रसादनं प्रच्छरदनविधारणाभ्यां वा प्राणस्य विषयवती वा प्रवृत्तिरुत्पन्ना मनसस्थितिनिबन्धनी विशोका वा ज्योतिष्मती वीतरागविषयं वा चित्तं स्वप्ननिद्रान्यनालम्बनं वा यथाभिमतध्यानाद् वा परमाणुपरमत्वान्तोऽस्य वशीकारः क्षीणवृत्तेरभिजातस्यैव मुनेर्ग्रहीतृग्राह्येषु तत्सतदञ्जनता समापत्तिः वृत्तिपरिशुद्धौ स्वरूपशून्ये वार्तमात्रनिर्भासा निर्वितर्का एत एव स विचारा निर्विचारा च सूक्ष्मविषया व्याख्याता सूक्ष्मविषयत्वं चालिङ्गपर्यवसानं ता एव सबीजत्समाधिः निर्विचारवैशारद्येध्यात्मप्रसादः ऋतंभरा तत्र प्रज्ञा श्रुतानुमानप्रज्ञाभ्यामन्यविषया विशेषार्थत्वात् तज्जत्संस्कारोऽन्यसंस्कारप्रतिबन्धी तस्यापि निरोधे सर्वनिरोधा निर्बीजसमाधिः इति श्रीपातञ्जले योगशास्त्रे समाधिनिर्देशो नाम प्रथमः पादः। अथ साधनपादः तपस्वाध्यायशलप्रनिधानानि क्रियायोगः समाधिभावनार्थक्लेशतनुकरणार्थश्च अविद्यास्मितारागद्वेषाभिनिवेशाः क्लेशाः अविद्याक्षेत्रमुत्तरेषां प्रसुप्ततनुविच्छिन्नोदाराणाम् अनित्याशुचिदुःखानात्मसु नित्यशुचिसुखात्मख्यातिरविद्या दुग्धरशलशक्त्योरेकात्मतेवास्मिता सुखानुषेद रागः दुःखानुषयद्वेषः स्वरसवाही विदुषोऽपि तथारूढोऽभिनिवेशः ते प्रतिप्रसवहेयाः सूक्ष्माः ध्यानहेयाः सद्वृत्तयः क्लेशमूलकर्माशयो दृष्टादृष्टजन्मवेदन्यः सतिमूले तद्विपाको जात्यायुर्भोगः ते लादपरितापफलाः पुण्यापुण्यहेतुत्वात् परिणामतापसंस्कारदुःखैर्गुणवृत्तिविरोधाच्च दुःखमेव सर्वमेवेकिनः हेयं दुःखमनागतं द्रष्टुदृष्टयोः संयोगो हेयहेतुः प्रकाशक्रियास्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यं विशेषाविशेषलिङ्गमात्रलिङ्गानि गुणपर्वाणि द्रष्टादृशिमात् शुद्धोऽपि प्रत्ययानुपश्चाः तदर्थ एव दृश्यस्यात्मा कृतार्थं प्रतिनष्टमप्यनष्टं तदन्यसाधारणत्वात् स्वस्वामिशक्त्योः स्वरूपोपलब्धिहेतुसंयोगः तस्य हेतुरविद्या तदभावात् संयोगाभावो हानं तद्विषये कैवल्यं विवेकख्यातिरविप्रवाहनोपायः तस्य सप्तधा प्रान्तभूमिप्रज्ञा योगाङ्गानुष्ठानात् अशुद्धिक्षयज्ञानदीप्तिरा विवेकख्यातेः यमनियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधिष्टाभंगानि अहिंसा सत्यास्तेय ब्रह्मचर्या परिग्रह यमः जातिदेशकालसमयानि विच्छिन्नाः सार्वभौमामावृतं शौच संतोष तपस्वाध्याय शौर्यपरिधानानि नियमाः वितर्कबाधने प्रतिपक्षभावनं वितर्काहिंसादय कृतकारिता नोदिता लोभक्रोधमोहपूर्वका मृदुमध्यादिमात्रा दुःखा ज्ञानानन्तफला इति प्रतिपक्षभावनम् अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरत्यागः सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम् अस्तेयप्रतिष्ठायां सर्वरत्नोपस्थानं ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः अपरिग्रहस्थैर्ये जन्मकथन्ता सम्बोधः शौचास्वागुत्सापरैरसंसर्गः सत्त्वशुद्धिसौ मनसैकाग्रेण जयात्मदर्शनयोग्यत्वानि च सन्तोषात् अनुत्तमसुखलाभः कायेन्द्रियसिद्धिरशुद्धिक्षयात् तपसः स्वाध्यायात् इष्टदेवता संप्रयोगः समाधिसिद्धिरीश्वरप्रणिधानात् स्थिरसुखम् आसनं प्रयत्नशैथिल्यात् अनन्तसमापत्तिभ्यां ततो द्वन्द्वानभिभातः तस्मिन् सति श्वासप्रश्वासयोः छेदप्राणायामः बाह्याभ्यन्तरस्तम्भवृत्तिर्देशकालसङ्ख्याभिः दीर्घसूक्ष्मः बाह्याभ्यन्तरविषयाक्षेपि चतुर्थः ततक्षीयते प्रकाशावरणं धारणासु च योग्यता मनसः स्वविषया संप्रयोगे चित्तस्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः ततः परमावश्यतेन्द्रियाणाम् इति श्रीपातञ्जले योगशास्त्रे साधन विभूतिनिर्देशो नाम तृतीयपादः
अथ कैवल्यपादः जन्मौषधी मंत्र तपस्समाधिजा सिद्धया जात्यंतर परिणाम कृत्या पुरात् निमित्तं प्रयोजकं प्रकृतीनां वर्णभेदस्तु तत्क्षेत्रिकवत् निरमाण चित्ताने पिता मात्रात् प्रवृत्तिभेदे प्रयोजकं चित्तज्ञ मनेकेषां तत् ध्यानज मनाशयं कर्मा शुक्ला कृष्णं योगिनः श्रीमितमितरेषां ततः सद्विपाकानुगुणानामेवा व्यक्तिर्वासनानां जातिदेशकालविवहितानाम् अप्यानन्तरसति संस्कारयोरेकरूपत्वात् तासामनादित्वं चाशिशो नित्यत्वात् हेतुफलाश्रयालम्बनैः सङ्गृहीतत्वादेषामभावे तदभावः अतीतानागतं स्वरूपतो ततो वेदात् धर्माणां ते व्यक्तसूक्ष्माः गुणात्मानः परिणामैकत्वात् वस्तुतत्वं वस्तुसाम्ये चित्तभेदात् तयोर्विभक्तपन्थाः न चैकचित्ततन्त्रं वस्तु तदप्रमाणकं तदा किं स्यात् तदुपरागापेक्षित्वा चित्तस्य वस्तु ज्ञाता ज्ञातं सदा ज्ञाता चित्तवृत्ते सत्प्रभव पुरुषस्य परिणामित्वात् न तत्स्वाभासं दृश्यत्वात् एकसमये चोभयानवधारणं चित्तान्तरदृष्टे बुद्धिबुद्धेरतिप्रसङ्गस्मृतिसङ्करश्च चितेरप्रतिसङ्क्रमाया सदाकारापत्तौ स्वबुद्धिसंवेदनं द्रष्टुदृष्टोपरक्तं चित्तं सर्वार्थं तदसङ्ख्ये वासनाभिप्रार्थं समीच्यकारित्वात् विशेषदर्शिना आत्मभावभावना विनिवृत्ति तदा विवेकनिम्नं कैवल्यप्राप्तं चित्तं तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः हानमेषां क्लेशवदुक्तं प्रसङ्ख्यानेऽप्यकुसीदस्य सर्वथा विवेकख्यातेर्धर्ममेघसमाधिः इति श्रीपातञ्जले योगशास्त्रे कैवल्यनिरूपणं नाम चतुर्थपादः समाप्तं योगदर्शनम्. छान झालं, एकदम मस्त, व्हेरी गुड. स्पष्ट आणि न अडखळता कुठे संपूर्ण म्हणलं.